श्री ऋणहर गणेश स्तोत्रम्। कैलास पर्वते रम्ये शंभुं चंद्रार्धशेखरं षडामार्ये समायुक्तं पप्रच्छ नगकन्यका पार्वत्युवाच देवेश परमेशान सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतम्। श्री शिव सम्यक् पृष्टं तव्या भद्रे लोकानां हितकाम्यया तत्सर्वं संप्रवक्ष्यामि सावधानावधारय। ओम अस्य श्री ऋणहर महागणपति स्तोत्रस्य सदाशिव ऋषिः अनुष्टुप् छन्दः। श्री ऋणहर महागणपतिर्देवता ग्लौं बीजं गः शक्तिः गौं कीलकं मम ऋणनाशने जपे विनियोगः। ओम गणेश अंगुष्ठाभ्यां नमः। ऋणं छिन्धि तर्जनाभ्यां नमः। वरेण्यं मध्यमाभ्यां नमः। हुं अनामिकाभ्यां नमः। नमः कनिष्ठिकाभ्यां नमः। फट् करतलकर पृष्ठाभ्यां नमः। एवं हृदयादिन्यासः। ध्यानम् सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिष्यस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य शवसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत् खण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावृतनाथ सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्य वाजित संख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनाथ सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेत पिशाचानां नाशनं स्मर्ति मात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिष्यस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य शवसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं ऋणहरिस्तोत्रं
तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरक्षमतां व्रजेत् खण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावृतनाथ सम्यक् क्षणमाशं प्रियतां व्रजेत् बृहस्पति समो ज्ञाने धने धनपतिर्भवेत् अस्य वाजित संख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनाथ सम्यक् वाञ्छितं फलमाप्नुयात् भूतप्रेत पिशाचानां नाशनं स्मर्ति मात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे महिष्यस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य शवसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरक्षमतां व्रजेत् खण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावृतनाथ सम्यक् क्षणमाशं प्रियतां व्रजेत् बृहस्पति समो ज्ञाने धने धनपतिर्भवेत् अस्य वाजित संख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनाथ सम्यक् वाञ्छितं फलमाप्नुयात् भूतप्रेत पिशाचानां नाशनं स्मर्ति मात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे महिष्यस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य शवसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरक्षमतां व्रजेत् खण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं
सहस्रावृतनात् सम्यक् क्षणमाशं प्रियतां व्रजेत् बृहस्पति शमो ज्ञाने धने धनपतिर्भवेत् अस्य वाजित संख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनात् सम्यक् वाञ्छितं फलमाप्नुयात् भूत प्रेत पिशाचानां नाशनं स्मर्ति मात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे महिष्यस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य शवसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत् खण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः एकविंशति संख्याभिः पुरश्चरणमीरितं सहस्रावृतनात् सम्यक् क्षणमाशं प्रियतां व्रजेत् बृहस्पति शमो ज्ञाने धने धनपतिर्भवेत् अस्य वाजित संख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनात् सम्यक् वाञ्छितं फलमाप्नुयात् भूत प्रेत पिशाचानां नाशनं स्मर्ति मात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे महिष्यस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य शवसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत् खण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः एकविंशति संख्याभिः पुरश्चरणमीरितं सहस्रावृतनात् सम्यक् क्षणमाशं प्रियतां व्रजेत् बृहस्पति शमो ज्ञाने धने धनपतिर्भवेत् अस्य वाजित संख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनात् सम्यक् वाञ्छितं फलमाप्नुयात् भूत प्रेत पिशाचानां नाशनं स्मर्ति मात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे
त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः रणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः रणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः रणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः रणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य शवसिद्धये सदैव पार्वतीपुत्रः रणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः रणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः रणनाशं करोतु मे। इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत्। खण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावृतनाथ सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्य वाजित संख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनाथ सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेत पिशाचानां नाशनं स्मर्ति मात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः रणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः रणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः रणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः रणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः रणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य शवसिद्धये सदैव पार्वतीपुत्रः रणनाशं करोतु मे। शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः रणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः रणनाशं करोतु मे। इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत्। खण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितं सहस्रावृतनाथ सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्य वाजित संख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनाथ सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेत पिशाचानां नाशनं स्मर्ति मात्रतः सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः रणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः रणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः रणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव
कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य शवसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशीनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत्। खण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावृतनाथ सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्य वाजित संख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनाथ सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेत पिशाचानां नाशनं स्मर्ति मात्रतः। सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिष्यस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य शवसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशीनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरशमतां व्रजेत्। खण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितं सहस्रावृतनाथ सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्य वाजित संख्याभिः पुरश्चरणमीरितं लक्ष्यमावृतनाथ सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेत पिशाचानां नाशनं स्मर्ति मात्रतः। सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिष्यस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य शवसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशीनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः
सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं ऋणहरिस्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरक्षमतां व्रजेत्। खण्डतोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं छिन्दि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते तदस्य शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितम् सहस्रावृतनाथ सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पति समो ज्ञाने धने धनपतिर्भवेत्। अस्य वाजित संख्याभिः पुरश्चरणमीरितम् लक्ष्यमावृतनाथ सम्यक् वाञ्छितं फलमाप्नुयात्। भूत प्रेत पिशाचानां नाशनं स्मर्ति मात्रतः। इति श्री कृष्णयामल तंत्रार्तर्गतम् ऋणहर गणपति स्तोत्रम् श्री गणेशार्पणमस्तु।